जय सिया राम, जय श्री बजरंगबली महाराज। प्रिय भक्तों, आप सभी को मेरा सादर नमस्कार। प्रिय भक्तों, 24 घंटे के अंदर आपके जीवन की बड़ी से बड़ी परेशानी, बड़े से बड़ा शत्रु और बड़ी से बड़ी नकारात्मक शक्तियां हमेशा हमेशा के लिए समाप्त हो जाएगी। प्रिय भक्तों, अगर आपके जीवन में परेशानी बहुत बड़ी है, आपका शत्रु आपको बिना वजह बार बार परेशान कर रहा है, आपके घर में हमेशा नकारात्मक शक्तियां बनी रहती हैं, आप हर जगह जाकर देख चुके हैं, आपको कहीं भी लाभ नहीं मिल रहा है, तो घबराइए मत। आज हम आपको जीवन के समस्त संकट को पल भर में हरने वाले परमवीर श्री हनुमान जी महाराज का एक सिद्ध हुआ चमत्कारी मंत्र सुनाने जा रही हूँ। अगर आपने किसी भी समय इस महामंत्र को सच्चे मन से पूरा सुन भी लिया तो यकीन मानिए तत्काल ही स्वयं बजरंगबली जी आपके जीवन की बड़ी से बड़ी परेशानी व संकट हर लेंगे। घर में बनी सभी नकारात्मक शक्तियाँ समाप्त हो जाएंगी, बड़े से बड़ा शत्रु व दुश्मनों से मुक्ति मिल जाएगी। प्रिय भक्तों, अगर आपको प्रभु श्री हनुमान जी महाराज पर पूरा भरोसा है तो निश्चय ही आपको श्री हनुमान जी महाराज की कृपा की अनुभूति होगी और जीवन में सुख ही सुख होगा। प्रिय भक्तों, आइए बिना देर किए इस महामंत्र को जाने। उससे पहले आप सभी भक्तों से छोटा सा निवेदन है कि यदि आप चैनल पर नए हैं तो चैनल को सब्सक्राइब करके कमेंट में जय श्री राम, जय बजरंगबली महाराज लिखकर अपनी हाजिरी अवश्य लगा दें। प्रिय भक्तों, मंत्र कुछ इस प्रकार है। ओम श्री वज्रदेहाय राम भक्ताय वायुपुत्राय नमोस्तुते। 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 ॐ श्री वज्रदेहाय राम भक्ताय वायुपुत्राय नमोऽस्तु ते। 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 ॐ ॐ श्री वज्रदेहाय राम भक्ताय वायुपुत्राय नमोऽस्तु ते। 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 ॐ श्री वज्रदेहाय रामभक्ताय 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 वायुपुत्राय नमोऽस्तु ते। ॐ ॐ श्री वज्रदेहाय राम भक्ताय वायुपुत्राय नमोऽस्तु ते। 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 ॐ ॐ श्री वज्रदेहाय राम भक्ताय वायुपुत्राय नमोऽस्तु ते। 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 ॐ श्री वज्रदेहाय राम भक्ताय वायुपुत्राय नमोऽस्तु ते।